रामः रामं रामेण रामाय रामात् रामस्य रामे हे राम रामात् रामस्य रामे राम रामः रामं रामेण रामाय रामः रामं रामेण रामाय रामात् रामस्य रामे हे राम रामात् रामस्य रामे राम कण्ठः कण्ठं कण्ठेन कण्ठाय कण्ठः कण्ठं कण्ठेन कण्ठाय कण्ठात् कण्ठस्य कण्ठे हे कण्ठ कण्ठात् कण्ठस्य कण्ठे कण्ठः लता लतां लतया लतायै लतालतां लतया लतये लतायाः लतायाः लतायां हे लते लतायाः लतायाः हेलते रमा रमां रमया रमायै रमा रमां रमया रमये रमायाः रमायाः रमायां हे रमे रमाया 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 हे रमे नदी नदी नद्या नद्यै नदी नदी नद्या नद्ये नद्याः नद्याः नद्यां हे नदी नद्याः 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 नदी अंकनी अंकनीं अंकन्या अंकन्ये अंकने अंकने अंकन्या अंकने अंकनी अंकनीं अंकन्या अंकन्ये अंकनी अंकने अंकन्या अंकने अंकनी अंकनीं अंकन्या अंकन्ये अंकनी अंकनी अंकन्या अंकने अंकन्याः अंकन्याः अंकन्यां हे अंकनी अंकन्या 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 अंकने पत्रं पत्रं पत्रेण पत्राय पत्रं पत्रं पत्रेण पत्राय पत्रं पत्रं पत्रेण पत्राय पत्रं पत्रं पत्रेण पत्राय पत्रात् पत्रस्य पत्रे हे पत्र पत्रात् पत्रस्य पत्रे पत्रः फलं फलं फलेन फलाय फलं फलं फलेन फलाय फलं फलं फलेन फलाय फलं फलं फलेन फलाय फलात् फलस्य फले हे फल फलात् फलस्य फले फलः पत्रं पत्रं पत्रेण पत्राय पत्रं पत्रं पत्रेण पत्राय पत्रात् पत्रस्य पत्रे हे पत्र पत्रात् पत्रस्य पत्रे पत्रः आखिरी पठा सः कः एषः सा का एषा सः कः एषः सा का एषा तं कम् एतं तं तं एतं तं कम् एतं तं तं एतं तेन केन एतेन केन केन एतेन तेन केन एतेन केन केन कस्मै कस्मै एतस्मै तस्मै तस्मै एतस्मै तस्मै कस्मै एतस्मै तस्मै तस्मै एतस्मै कस्मात् कस्मात् एतस्मात् तस्मात् तस्मात् एतस्मात् कस्मात् कस्मात् एतस्मात् तस्मात् तस्मात् एतस्मात् कस्य कस्य एतस्य तस्य कस्य एतस्य तस्य कस्य एतस्य तस्य कस्य एतस्य तस्मिन् कस्मिन् एतस्मिन् तस्मिन् कस्मिन् एतस्मिन् तस्मिन् कस्मिन् एतस्मिन् तस्मिन् कस्मिन् एतस्मिन् सा का एषा सा का एषा सा का एषा सा का एषा तां काम् एतां तां तां एतां तां काम् एतां तां तां एतां कया कया एतया कया कया एतया कया कया एतया कया कया एतया कस्य कस्य एतस्यै कस्य कस्य एतस्य कस्य कस्य एतस्यै कस्य कस्य एतस्य कस्य कस्य एतस्यै कस्य कस्य एतस्य कस्याः कस्याः एतस्याः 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 कस्यां कस्यां एतस्यां कस्याः कस्याः एतस्याः कस्यां कस्यां एतस्यां कस्याः कस्याः एतस्याः प्रपरापसं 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 अनु अवनिस्नि अनु
कुतः कथं किमर्थं किं कुत्र कति कदा किं कुत्र कति कदा किं कुत्र कति कदा किं कुत्र कति कदा कुतः कथं किमर्थं कुतः कथं किमर्थं कुतः कथं किमर्थं कुतः कथं